पदये वृक्षाणां पदये नमो नमो भुवन्तये वायुस्थितायो गदीनां पदये नमो नमः मन्त्रिणे पारिवाक्षाणां पदये नमो नमः उच्चैर्घोषाय क्रन्दयते पतीनां पदये नमो नमः कृष्णाय दया धावते स्वानां पदये नमो नमः सहमानाय व्याधिनाभ्यादिनिर्णानां पदये नमो नमो निगङ्गिरे गगुभास्तेनानां पदये नमो नमो निचेरवे परिचराय रण्यानां पदये नमो नमो पञ्चदे परिपञ्चदे स्थायूनां पदये नमो नमो निगङ्गिर विभुरिमदे तस्कराणां पदये नमो नमः श्रीगायभ्यो जिदाग्निसर्भ्यो क्षणतां पदये नमो नमो शिवभ्यो नित्यञ्चाभ्यो विग्रन्थानां पदये नमो नमः कृष्ण नमः उषे गिरे गिरितराय कोलञ्चानां पदये नमो नमः इकुमद्विजोदानिष्टवो नमो नमः